Hare Krishna, everyone. I welcome you all on this auspicious Ekadashi day for Bhagavad Gita Shloka recitation. All glories to A.C. Bhaktivedanta Swami Maharaj. All glories to Srila Prabhupada. All glories to Jai Pataka Swami Maharaj. All glories to Temple President, His Grace Namanishta Das Prabhuji. And all glories to all our devotees. Now we will be starting with Mangala Charan and Bhagavad Gita Mahatmya, which will be done by Krishnaveni Mataji. And then afterwards there will be a temple puja, and then after that the chapter recitation will start. Hare Krishna. Hare Krishna Mataji. Hare Krishna everyone. Yes, Mataji, you can start. Om Ajnanatimirandhasya Jnananjanashalakaya Chakshurunmilitam Yena Tasmai Shri Gurave Namaha. Shri Chaitanya Manobhishtam Thapitam Yena Bhutale Swayam Rupa Katamahyam Dadati Swavatantikam. Vandeham Shri Guroh Shriyutapadakamlam Shri Gurum Vaishnavanshcha Shri Rupam Sagrajatam Sahagana Raghunadanvitam Tam Sajivam Sadvaitam Savadhutam Parijana Sahitam Krishna Chaitanya Devam Shri Radha Krishna Padan Sahagana Lalita Shri Vishakhanvitanshcha हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। नमः ॐ श्री विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्निति नामिने नमस्ते सारस्वते देवे गौरवाणी निर्विशेषशून्यवादी पाश्चात्यदेशतारिणे जय श्री चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे। जय श्री कृष्ण। गीता मंत्र। गीता शास्त्रमिदं पुण्यं यः पठेत् प्रयतः पुमान् विष्णोः पदमवाप्नोति भयशोकात् विवर्जितः। One who with a regulated mind recites with devotions the Bhagavad Gita scripture, which is the bestower of all virtue, will attain to a holy abode such as Vaikuntha, the residence of Lord Vishnu, which is always free from the mundane qualities based on fear and lamentation. गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति हि पापानि पूर्वजन्मकृतानि च. If one reads Bhagavad Gita very sincerely and with all seriousness, then by the grace of the Lord, the reactions of his past misdeeds will not act upon him. मलनिर्मोचनपुंसां जलस्नानं दिने दिने सकृद्गीताम्बसि स्नानं संसारमलनाशनम्. One may cleanse himself daily by taking a bath in water, but if one takes a bath even once in the sacred Ganges water of Bhagavad Gita, for him the dirt of material life is altogether vanquished.
गीता सुगीता कर्तव्या किमन्यैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्माद्विनिसृता. Because Bhagavad Gita is spoken by the Supreme Personality of Godhead, one need not read any other Vedic literature. One need only attentively and regularly hear and read Bhagavad Gita. In the present age, people are so absorbed in mundane activities that it is not possible for them to read all the Vedic literatures. But this is not necessary. This one book, Bhagavad Gita, will suffice because it is the essence of all Vedic literature and especially because it is spoken by the Supreme Personality of Godhead. भारतामृत सर्वस्वं विष्णोर्वक्त्रापि निःसृतं गीता गंगोदकं पीत्वा पुनर्जन्म न विद्यते. By drinking the Ganges water of the Gita, the divine quintessence of the Mahabharata, emanating from the holy lotus mouth of Lord Vishnu, one will never take rebirth in the material world again. In other words, by devotionally reciting the Gita, the cycle of birth and death is terminated. सर्वोपनिषदो गावो दोग्धा गोपालनन्दन पार्थो वत्स सुधीर्भोक्ता दुग्धं गीतामृतं महत्. All the Upanishads are like a cow, and the milker of the cow is Lord Sri Krishna, the son of Nanda. Arjuna is the calf. The beautiful nectar of the Gita is the milk, and the fortunate devotees of fine theistic intellect are the drinkers and the enjoyers of that milk. Ekam shastram devaki putra geetam, eko devo devaki putra eva, eko mantrasya namani yani, karmapyekam tasya devasya seva. There need not be only one holy scripture. The divine Gita sung by there need be only one holy scripture. The divine Gita sung by Lord Sri Krishna, only one worshipable Lord Sri Krishna, only one mantra, his holy names. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, and only one duty, devotional service unto that supreme worshipable Lord Sri Krishna. Hare Krishna. Thank you, Mataji. Hare Krishna. Hare Krishna.
Sit in front of Deeptis. Hare Krishna everyone. So we'll start with the sloka chanting. Krishna Veni Mataji. Okay, who's screen sharing? Hare Krishna, Chitra Swami Mataji. Jani Mataji, Hare Krishna. Hare Krishna Mataji, Hare Yes. Krishna. Mataji, please go live. It's already live. It's already live. Chitra Mataji, Hare Krishna. Mataji, please do screen sharing. Yes, Mataji. Ji, Hare Krishna. Hare Krishna everyone. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. नमो भगवते वासुदेवाय अथ प्रथमोऽध्यायः अर्जुनविषादयोगो नामः धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामका पाण्डवश्चैव किमकुर्वत सञ्जय सञ्जय उवाच दृष्टा तु पाण्डवानीकां व्यूढो दुर्योधनस्तथा आचार्यामुपसङ्गम्य राजा वयमब्रवीत् पश्यैतां पाण्डुपुत्राणामाचार्या महतीं च व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महाश्वासा भीमार्जुनसमायुधि युयुधानो विराडश्च द्रुपदश्च महारथः दृष्टकेतु
शेकितान काशीराजस्य वीर्यवान् पुरोजित् कुन्दिभोजश्च शैब्यश्च नरपुङ्गवः युधामान्यश्च विक्रान्ता उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयश्च सर्व एव महारथः अस्माकं तु विशिष्टा ये तानि बोधा द्विजोत्तम नायका मम सैन्यस्य सञ्चार्तं तान् ब्रवीते भवान् भीष्मश्च कर्णश्च कृपश्च समितिश्चयः अश्वत्थामा विकर्णश्च समदत्तिस्तदैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविता नानाशास्त्रप्रहरणा सर्वे युद्धविशारदः अपर्याप्तं ततस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यदा भागमवस्थिता भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु वृद्धा पितामह सिंहनादं यस्य शङ्खं तं नौ प्रतापवान् तत शङ्खश्च प्रणवानगौमुखा सहसैवाभ्यहन्दसा शब्दतो मुखरोऽभवत् ततः शैतिर्हर्ये युक्ते महती सन्दने स्थितौ माधवा पाण्डवश्चैव दिव्यशङ्खौ प्रदम्हितौ पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जय रौण्डं दं न महाशङ्खं भीमाकर्मावृकोदरा अनन्दविजयं राजा कुन्दीपुत्रो युधिष्ठिरः नकुला सह देवश्च सुकोशामणिपुष्पकः काश्यश्च परमेशः स शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकिश्च पराजिता द्रुपदो द्रौपदेयश्च सर्वेषां पृथिवीपते सौभद्रश्च महाबाहो शङ्खदम्नो पृथक् पृथक् सघोषोदार्तराष्ट्राणां हृदयानि वृधारया नभश्च पृथिवींश्चैव तुमुलोऽभ्यानुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वज प्रवृत्ते शास्त्रे सम्पाते धनुरुद्यम्य पाण्डवा ऋषिकेशं तदा वाक्यम् इदं महामहीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयामि अच्युता यावत् एतानि निरीक्षेऽहं योद्धुं कामान् अवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योतस्यामान् आवेक्षेऽहं या एतेऽत्र समागताः धार्तराष्ट्राय दुर्बुद्धेर्युद्धे प्रिया चिकीर्षवा संजय उवाच एवम् उक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोर्मध्ये स्थापयेतैव रथोत्तमम् भीष्मद्रोणप्रमुक्ताः सर्वेषां च महीक्षितम् उवाच पार्थ पश्यैतान् समवेतान् कुरुन् इति तत्र पश्यत् स्थितान् पार्थ पितॄन् अथा पितामह आचार्यान् मतुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा स्वशुरान् सुहृदाश्चैव सेनयोरुभयोरपि तान् समीक्ष्य कौन्तेय सर्वान् बन्धून् अवस्थितान् कृपया परयाविष्टो विषीदन् इदम् अब्रवीत् अर्जुन उवाच दृष्ट्वेमां स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संसृते हस्ता त्यक्त्वा त्यक्चैव परिदह्यते न च शक्नोम्य अवस्थातुं ब्रह्मैतैव च मे मनः निमित्तानि च पश्यामि विप्रैतानि केशव न च श्रेयो नुपश्यामि हत्वा स्वजनम् आहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषाम् अर्थे काङ्क्षितं नो राज्यं भोगा सुखानि च त इमे वशिता युद्धे प्रणंश्च त्यक्त्वा धनानि च आचार्या पितरस्पुत्रास् तथैव च पितामह मतुलान् स्वशुरान् पौत्रान्
सम्बन्धिनस्तथा एतान्न हन्तुम् इच्छामि नतोऽपि मधुसूदन अपि त्रैलोक्यराजस्य हेतो किं नु मही कृते निहत्या दातराष्ट्रान्न का प्रति सज जनार्दन। पापम् एव शयत् अस्मान् हत्वैतान् अतातिनः तस्मान्नर्ह वयं हन्तुं दार्तराष्ट्रं सबन्धवान् स्वजनं हि कथं हत्वा सुखी न श्याम माधव यदि अपि एतेन पश्यन्ति लोभोपहत चेतसा कुलाक्षया कृतं दोषं मित्राद्रोहे च पातकं कथं न ज्ञेयम् अस्माभिः पापाद् अस्मान् निवर्तितुं कुलक्षया कृतं दोषं प्रापश्याभिः जनार्दन कुलक्षये प्रणश्यन्ति कुलाधर्मा सनातनः धर्मे नष्टे कुलं कृत्स्नम् अधर्मो अभिभवीत्युता अधर्माभिभवत् कृष्ण प्रद्युष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वर्ष्णेया जायते वर्णशङ्करः शङ्करो नरकायैव कुलज्ञानं कुलस्य च पतन्ति पितरो येषां लुप्ता पिण्डोदका क्रियः दोषैः कुलज्ञानं वर्णशङ्करकराख्यः उत्साद्यन्ते यति धर्मा कुलाधर्मश्च शाश्वतः उत्सन्न कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवितीति अनुश्रुष्मा अहो बता महत् पापं कृत्युं व्यवसिता वयं यद्राज्यसुखालोभेन हन्तुं स्वजनम् उद्यता यदि माम् अप्रतीकारम् अश्राश्रतं शास्त्रपायनः धृतराष्ट्ररणे हन्युस्तन्मे क्षेमातरं भवेत् सञ्जय उवाच एवम् उक्तार्जुना सङ्ख्ये रातोपास्त उपविशत् विसर्ज्य सशरं चापं शोकान् संविघ्नमानसः। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायै योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। I'll unmute everyone. Please chant Hare Krishna Mahamantra once and then we'll go to the second chapter. Hare Krishna Hare Krishna, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Rama, Rama Rama, Hare Hare Hare, Hare. Hare Krishna, Hare Krishna, Krishna Krishna. ॐ नमो भगवते वासुदेवाय अथ द्वितीयोऽध्यायः। Hare Krishna. Tam tata kripaya vish Sanjaya uvacha. Tam tata kripaya visham ashtraponakshulekshanam. Visidantamidam vakyam uvacha madhusudanaha. Shri Bhagavan uvacha kutasva kashmalamidam vishame samupastitam. Anarajustam asvargyam akirti karam arjuna. क्लैब्यमास्मा गमापार्था नैतत्त्वयि उपपद्यते शूद्र हृदय दौर्बल्यं त्वक्तोत्तिष्ठ परन्तपा अर्जुन उवाच कथं भीष्म अहं सांख्ये दृढं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजाररिसूदन गुरून् हत्वा हि महानुभावान् श्रेयो गुरून् अत्वात् कामांस गुरून् इहैव भुञ्जेव भोगान् रुधिरप्रतिज्ञा न चैतद्विद्मा कतरं नो गरीयो यद्वा जयेम यदि वा नो गज्जयेयुः यानेव हत्वा न जिजीविषामस्ते अवस्थिता प्रमुखे धार्तराष्ट्रः कार्पण्यदोषोपवता स्वभावा पृच्छामि त्वां धर्मसमुदचेतः यस्य निश्चितं ब्रूहि तन्मे शिष्यस्तेहं साधिमां त्वां प्रपन्नम्। Next श्लोक please show. न हि प्रपश्यामि ममानुपद
ममानुपद्यात् न यच्चोक्तुम् उच्चोषणम् इन्द्रियाणाम् अवाप भूमाम् असपत्नवरुद्धं राज्यं सुराणाम् अपि चाधिपत्यम्। संजय उवाच एवम् उक्ता ऋषिकेश, please flip the page. एवम् उक्ता ऋषिकेश गुडाकेशपन्तः योऽसीति गोविन्दम् उक्ता तूष्णीं बभूवः। तमुवाच ऋषिकेशः प्रहसनीय भारत सेनयोरुभयो मध्ये विषीदन्तमिदं वचः। अशोच श्रीभगवानुवाच अशोचाननुशोचस्त्वं प्रज्ञावादां सभाषसे गतासून् अगतासून् च नानुशोचन्ति पंडितः। न त्वेवाहं जातु नासं न त्वं नेम जनाधिपः न चैव न भविष्यामः सर्वे वयम् अतः परम्। देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्ति धीरस्तत्र न मुह्यति। माता स्पर्शास्तु कौन्तेया शीतोष्णा सुखदुःखदा अगामपायिनो नित्या तां तितिक्षस्य भारत। यं हि न व्यतीयन्ति एते पुरुषं पुरुषार्षभा समदुःखा सुखं धीरं सो अमृत्वाय कल्पते। नासुतो विद्यते भावो न भावो विद्यते सतः उभयोरपि दृष्टस्तास्तु अन्यो तत्त्वदर्शिभिः। अविनाशि तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्य न कश्चित् कर्तुमर्हसि। अन्तवन्त इमे देहा नित्य उक्ता शरीरिणा अनाशिनो प्रमेयस्य तस्माद्युक्तस्य भारत। य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते। न जायते म्रियते वा कदाचित् नायं भूत्वा भविता न भूयः अजो नित्यो शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे। वेदविनाशमनित्यं या एनमजम् अव्ययम् कथं स पुरुषः पार्थ कं घाटयति हन्ति कम्। वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरो अपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि सम्यानि दमाति देहि। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावका न चैनं क्लेदयन्ति आपो न शोषयति मारुता। अच्छेदोऽयम् अध्यारो अयम् अक्लेदो अशोष एव च नित्य सर्वगतः स्थाणु अचलो अयं सनातनः। हरे कृष्ण। अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्यो अयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि। अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैनं शोचितुमर्हसि। जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्ममृतस्य च तस्माद् अपरिहार्ये अर्थे न त्वं शोचितुमर्हसि। अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनानि एव तत्र का परिदेवना। आश्चर्यवत् पश्यति कश्चित् एनम् आश्चर्यवत् वदति तथैव चान्यः आश्चर्यवच्चैनम् अन्यः शृणोति श्रुत्वापि एनं वेद न चैव कश्चित्। देहि नित्यम् अवद्यो अयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि। स्वधर्मम् अपि चावेक्ष्य न विकम्पितुमर्हसि। धर्म्याद्धि युद्धात् श्रेयो अन्यत् क्षत्रियस्य न विद्यते। यदृच्छया चोपपन्नं स्वर्गद्वारम् अपावृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धम् ईदृशम्। अथ चेत् त्वम् इमं धर्म्यं सङ्ग्रामं न करिष्यसि तथा स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि। अकीर्तिं चापि भूतानि कथयिष्यन्ति ते अव्ययं सम्भावितस्य कीर्तिर्मरणात् अतिरिच्यते। भयाद्रणाद् उपरतं मंस्यन्ते त्वां महारथा येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम्। अवाच्यवादांश बहून् वदिष्यन्ति तवाहिता निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम्।
हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीं तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयो ततो युद्धाय युज्यस्व नैवं पापम् अवाप्स्यसि येषा ते अभीता साङ्ख्ये बुद्धिर्योगे तु इमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशो अस्ति प्रत्यवायो न विद्यते स्वल्पमपि यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिरेकेह कुरु नन्दन बहुशाखाह्यनन्ताश्च बुद्धयो अव्यवसायिनः यामिमां पुष्पितां वाचं प्रवदन्त्यव्यप्यश्चितः वेदवादरता पार्था नान्यदस्तीति वादिना कामात्मानः स्वर्गपरा जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तया परतचेतसां व्यवसायात्मिका बुद्धिः समाधो न विधीयते त्रैगुण्यविषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावान् अर्थ उदपाने सर्वथा सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफल हेतुर्भुर्मा ते सङ्गो स्वकर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्यो समो भूत्वा समत्वं योग उच्यते दूरेणाह्यवरं कर्म बुद्धियोगधनञ्जय बुद्धौ शरणमन्विच्छ कृपणा फलहेदवः बुद्धियुक्तो जातदीह उभे सुकृतदुष्कृति तस्मात् योगाय युज्यस्व योगकर्मस्तु कौशलं कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ता पदं गच्छन्त्यनामयम् यदा देमोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्धासि निर्वेदी श्रोतव्यस्य श्रुतस्य च श्रुति विप्रतिपन्न ते यदास्त्याश्रुति निश्चला समाधावचला बुद्धिस्तदा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव स्थिततिं किं प्रभाषेत किमासीता व्रजेत किं श्रीभगवानुवाच प्रजहाति यथा कामान् सर्वान् पार्थ मनोगतान् आत्मन्येवात्मना तुष्टा स्थितप्रज्ञस्तदोच्यते दुःखेषु दिक्मना सुखेषु विगतस्पृहा वीतरागभयक्रोधा स्थितधीर्मुनिरुच्यते य सर्वत्र नाभिस्नेह तत्प्राप्य शुभाशुभं नाभिनन्दति न त्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कुर्मो अग्निव सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्युस्य परं दृष्ट्वा निवर्तन्ते यदतो ह्यपि कौन्तेया पुरुषस्य विपश्चिता इन्द्रियाणि प्रमादीनि हरन्ति प्रसवं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसा स्तङ्गस्तेषोपजायते स्तङ्गात् सञ्जायते कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहः स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषावियुक्तस्तु विषयानिन्द्रियैश्चरन् आत्मवैश्यर्विधीयत्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रपन्नचेतसा ह्याशु बुद्धिपर्यवतिष्ठते
नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतश्शान्तिरशान्तस्य कुतः सुखम् इन्द्रियाणां हि शरदां यन्मनो अनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावाम्बसि तस्मा यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता यानि सा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनिः आपूर्यमाणमजलप्रतिष्ठा समुद्रमापां प्रविशन्ति यत् तत्कामयं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय काम य सर्वान् पुंसादि निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एष ब्राह्मी स्थितिवार्ता नैनां प्राप्य विमोह्यति स्थिता सम्बन्धकाले अपि ब्रह्मनिर्वाणमृच्छति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याय योगशास्त्रे श्रीकृष्णार्जुनसंवादे गीताविषयसङ्ग्रहः द्वितीयोऽध्यायः समाप्तः। हरे हरे कृष्ण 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 हरे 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 राम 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 हरे हरे राम राम हरे हरे कृष्ण हरे राम राम हरे हरे कृष्ण। अथ तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच जायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणाम् अनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यस्यनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते ह्यवशः कर्म सर्वप्रकृतिजैः कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियाणार्थविमूढात्मा मिथ्याचारः स उच्यते यस्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते नियतं कुरु कर्मत्वं कर्मजायो ह्यकर्मणः शरीर यात्रापीच्यते न प्रसिद्धे अकर्मणः यथार्थात् कर्मणो नत्र लोकोऽयं कर्मबन्धनः। Some disturbance is that. Please take care of your audio. अभी करना है वीडियो है बेटी। Hare Krishna Mataji. Disturbance. Shall I start? 1 minute. Hare Hare Krishna. Krishna. Hare Krishna. तस्मादसक्तसततं कार्यं कर्म Hare समाचर Krishna. सदाचरं कर्म परमाप्नोति पुरुषः Hare Krishna Mataji. जनकामयः लोकसङ्ग्रहमेवापि सम्पश्यन् Hare Krishna. Hare Krishna. Hare Krishna. Mataji Janvi Mataji. Hare Krishna Mata. Hare Krishna Mataji. Hare Krishna. पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन Hare Krishna. राधिका माताजी Hare Krishna Mataji. Rest of the Matajis, please mute yourself. Only Namita Mataji will start Okay. chapter 3 recitation. Thank you so much Mataji. Hare Krishna. Hare Krishna. From Shloka 8, Niyatam Kuru Karmatvam Karmajayo Karmanaha Sharirayatra Pichate Na Prasiddheda Karmanaha Yajñartat Karmanonyatra Lokoyam Karma Bandhanaha Tadartam Karma Kaunteya Mukta Sangas Samachara Sahayajña Prajasrashta Purovacha Prajapatihi Anena Prasavischadvam Esha Ostishtak Akamakdhok
देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यथ इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः तैदत्तान प्रदायेभ्यो यो भुङ्क्तेस्तेन एव सः यज्ञशिष्टासिनः सन्तो मुच्यन्ते सर्वखिल्बिषैः भुञ्जते ते त्वघं पापाः ये पचन्त्यात्मा कारणात् अन्नाद् भवन्ति भूतानि पर्जन्यादन्न सम्भवः यज्ञाद् भवति पर्जन्यो यज्ञकर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्मा नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति हयः अघायुरीन्द्रया रामो मोघं पार्थ स जीवति यस्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवाः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृतेनार्तो नाकृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयाः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषः कर्मण्येव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहम् एवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनाः स यत् प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तम् अवाप्तव्यं वर्त एव च कर्मणि यदि ह्यहं न वर्तेयं जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः उत्सिदेयुरिमे लोकाः न कुर्यां कर्म चेदहं शङ्करस्य च कर्तास्याम् उपहन्याम् इमः प्रजाः सक्ता कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांस तथा सक्तः चिकीर्षुर्लोक संग्रहं न बुद्धिभेदं जनयेत् अज्ञानां कर्म संगिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कार विमूढात्मा कर्ताहम् इति मन्यते तत्त्वम् इति महाबाहो गुणकर्म विभागयोः गुणाः गुणेषु वर्तन्ते इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृष्णविदो मन्दान् कृष्णविन्ना विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा यद्यस्वा विगतज्वराः ये मे मतम् इदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो अनसूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये त्वेतदभ्यसूयन्तो नानुतिष्ठन्ति ते मतम् सर्वज्ञानविमूढास्तान् विद्धि नष्टान् चेतसाः सदृशं चेष्टते स्वस्याः प्रकृते ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्ना वशम् आगच्छेत तौ ह्यस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पूरुषः अनिच्छन्नपि वार्ष्णेय बलादिव नियोजिताः श्रीभगवानुवाच काम एष क्रोध एष रजोगुणसमुद्भवः महाशनो महापात्मा विद्येनम् इह वैरिणम् धूमेनाव्रियते वह्निः यथा दर्शो मलेन च यथोल्बेनावृतो गर्भ तथा तेनेदम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेण नलेन च इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानमुच्यते एतैर्विह
एतैर्विमोह यस्तेषः ज्ञानम् आवृत्य देहिनं तस्मात् त्वम् इन्द्रियण्यादौ नियम्य भरतर्षभ पाप्मानं प्रजहिह्यनं ज्ञानविज्ञानं नाशनम् इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनसस्तु परा बुद्धिः यो बुद्धे परतस्तु साः एवं बुद्धेः परं बुद्ध्वा संसप्यात्मानमात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः। हरे कृष्ण हरे कृष्ण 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 हरे हरे राम हरे हरे राम हरे राम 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 हरे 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 कृष्णा कृष्णा राम कृष्णा राम हरे हरे राम हरे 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 राम हरे राम राम हरे राम हरे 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 कृष्णा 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 हरे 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 राम हरे राम हरे हरे राम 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 हरे हरे चैप्टर 4 संगीता मैया माता जी स्टार्ट। हरे कृष्ण माता जी। हरे कृष्ण। ओम नमो भगवते वासुदेवाय। अथ चतुर्थोऽध्यायः ज्ञानयोगः। श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययं विवस्वान्मनवे प्राह मनुरिक्ष्वाकवे अब्रवीत्। एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकालेनेह महता योगो नष्टा परन्तपा। स एवायं मया तेत्या योगप्रोक्ता पुरातना भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वता कथमेतद्विजानीयां त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्ता परन्तपा। अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे। जन्म कर्म च मे दिव्यं एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। वीतरागा भया क्रोधा मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा भूतमद्भावामागताः। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्ता इह देवताः। क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा। चातुर्वर्ण्यं मया सृष्टं गुणकर्मा विभागशः तस्य कर्तारमपि मां विद्य कर्तारमव्ययम्। न मां कर्माणि लिम्पन्ति न मे कर्माफले स्पृहा। मां यो अभिजानाति कर्मभिर्न सा बध्यते। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतम्। किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे अशुभात्। कर्मणो ह्यपि बोद्धव्यं च विकर्मणः
अकर्मणश्च मुपोद्धव्यं गहना कर्मणो गतिः कर्मण्यकर्मय पश्येत कर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु सा युक्ता कृत्स्नकर्मकृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहु पण्डितं बुधाः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्योऽभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यता चित्ता सर्वा परिग्रहा शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छालासधा सन्तुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतासङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरता कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महवि ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैवातेन गन्तव्यं ब्रह्मकर्मा समाधिना दैवमेवापरे यज्ञं योगिना पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजाय जुह्वति श्रोत्रादीनिन्द्रियाण्येने संयमाग्निषु जुह्वति शब्दादीन् विषयानन्या इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमा योगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययाज्ञानस्तपोयज्ञाः योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतया संशिता व्रताः अपाने जुह्वति प्राणं प्राणे अपानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामापरायणाः अपरे नियता आहारा अप्राणानां प्राणिषु जुह्वति सर्वेप्येते यज्ञविदो यज्ञक्षपिता कल्मषाः यज्ञाशिष्टामृता भोजो यान्ति ब्रह्मा सनातनम् नायं लोकोऽस्त्य यज्ञस्य कुतोऽन्य कुरु सत्तमा एवं बहुविधा यज्ञाः वितता ब्रह्मणो मुखे कर्मजां विद्दितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयाद् यज्ञात् ज्ञानयज्ञा परन्तपा सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानं ज्ञानिना तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डवा येन भूतान्यशेषेण द्रक्ष्यस्यात्मान्यतो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमा सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि यथेदांसि समिद्धोऽग्निः ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धवान् लभते ज्ञानं तत्परा संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अज्ञश्च श्रद्धदानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्तकर्माणं ज्ञानसञ्छिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जया तस्मादज्ञानसम्भूतं हृत्स्थं ज्ञानासीनात्मनः चित्वैनं संशयं योगं
आतिष्ठोत्तिष्ठ भारत। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानयोगो नाम चतुर्थोऽध्यायः। हरे हरे कृष्णा कृष्ण हरे हरे कृष्णा कृष्ण कृष्णा कृष्ण कृष्णा कृष्ण हरे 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 राम राम हरे हरे राम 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 हरे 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 राम हरे राम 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 हरे राम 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 कृष्ण हरे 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 कृष्ण कृष्ण राम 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 हरे हरे राम राम हरे राम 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 हरे हरे राम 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 हरे हरे राम राम हरे राम राम हरे हरे राम कृष्ण अथ पंचमाध्याय कृष्ण भावना भवित कर्मयोग। अर्जुन उवाच संन्यासं कर्मणा योगं च Mataji, संयेय 1 minute. Mataji, 1 minute. Please kindly mute, please. Please mute everyone. Mataji, you can lock Mataji otherwise. I think it is better to lock everyone except. Yes. yes हरे कृष्ण। Unmute Mataji. हरे हरे कृष्णा। Now my voice is clear. Yes, Mataji, you can start. हरे कृष्ण। अथ पंचमाध्याय अर्जुन उवाच संन्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यत्श्रेययेतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच संन्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयस्तु कर्म संन्यास्यात् कर्मयोग विशिष्यते। ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वः हि महाबाहो सुखं बन्धात् प्रमुच्यते। साङ्ख्ययोगौ पृथक् बालः प्रवदन्ति न पण्डितः एकमप्यस्थितः सम्यक् उभयोर्विन्दते फलम्। यत् साङ्ख्यैः प्राप्यते स्थानं तत् योगैरपि गम्यते। एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति। संन्यासस्तु महाबाहो दुःखमाप्नुत योगतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्यते तत्त्ववित् पश्यन् शृणन् स्पृशन् जिघ्रन् अस्वन् गच्छन् स्वपन् स्वशन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन् अपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन्। ब्रह्मण्याध्याय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्बसा। कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये। युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते। सर्वकर्माणि मनसा संन्यास्यास्ते सुखं वशी नवद्वारे पुरे देहि नैव कुर्वन् कारयन्। न कर्तृत्वं न कर्माणि
लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते नादत्ते कश्चित् पापं न चैवं सुकृतं विभुः अज्ञानेनावृतं ज्ञानं विनमुह्यति तपः ज्ञानेन तु तद्ज्ञानं येषां नाशितमात्मनः तेषामादित्यवज्ज्ञानं प्रकाशयति परम् तद्बुद्ध्याय सदात्मानः सन्निष्ठा तत्परायणः गच्छन्त पुनरावृत्तिं ज्ञाननिर्धूतकल्मषः विद्या विनय संपन्ने ब्रह्मणे गविहस्थिनि सुनीचैव स्वपाके च पंडितः समदर्शिनः इहैव सर्गो येषां मे स्थितं मनः निर्द्वन्द्वो हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न प्रह्युष्येत् प्रियं प्राप्य हरे कृष्णा श्लोका 20 न प्राहुष्येत् प्रियं प्राप्य न द्विजेत् प्राप्य चाप्रियं स्थिरबुद्धिरसम्मूढ ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शस्य सक्तात्मा विन्दत्यात्मनि यत् सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते ये हि संस्पर्शजा भोगा दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः सोढुं प्राक्शरीरो विमक्षणात् कामक्रोधद्भवद्वेगं य स सुखः स सुखी नरः यो अन्तः सुख अन्तरारामः तथा अन्तर्यतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतधिगच्छति लभन्ते ब्रह्मनिर्वाण मृषयः क्षीणकल्मषः छिन्दद्वेधा यथात्मानः सर्वभूतहिते रतः कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम् स्पर्शन् कृत्वा बहिर्बाह्यं चक्षुः च एव अन्तरे भ्रुवः प्राणपानो समो कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियो मनोबुद्धिर्मुनिर्मोक्षपरायणः विगतेच्छा भयक्रोध यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति इति तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यया योगशास्त्रे श्रीकृष्णार्जुनसंवादे अध्याय भक्तिवेदान्तभाष्य सम्पूर्णम् हरे कृष्णा Hare Krishna, Hare Hare Krishna, Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Rama, Rama, Hare Rama Rama, Rama, Rama Hare Rama, Hare. Hare Rama Hare Krishna. After muting everyone, how come they get unmuted? I don't know. So sorry for the inconvenience. And again, I'm telling everyone that please mute yourself. सब आप unmute कर रहे तो कैसे सुनाई देगा? See, again they are unmuting. I don't know. After muting everyone also again they are unmuted. Hare Krishna.
Swati Mataji. Yes, Mataji. Make me co-host. I'll do that muting everyone. Okay, Hare Krishna Mataji. Mataji. Mataji, I am there. Please make me co-host. Okay. Swati Mataji. Okay, Mataji. Hare Krishna. Most of them are unmuted, Mataji. You can make one more co-host, Mataji. There's an option if you want. Lalita Mataji. ये इससे ग्रिल पोछा था ना, वो फेंक दिया ना, काला आ गया ना। हाँ वही। Hare Krishna, Swati Mataji. Hare Krishna. Thank you, Mataji. I'll do that. Hare Krishna, Shri Kamala Mataji. जी Mataji. Hare Krishna Mataji. जी Hare Krishna. ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ षष्ठोऽध्यायः। श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः। यं सन्न्यासमिति प्राहुर्योगं तं विद्धि पाण्डव। न ह्यसन्न्यस्तसङ्कल्पो योगी भवति कश्चन। आरुरुक्षो मुनेर्योगं कर्म कारणमुच्यते। योगारूढस्य तस्यैव शमः कारणमुच्यते। यदा हिनेन्द्रियार्थेषु न कर्मस्वनुषज्यते सर्वसङ्कल्पसन्न्यासी योगारूढस्तथोच्यते। उद्धरेदात्मनात्मानं नात्मानमवसादयेत्। आत्मैव ह्यात्मनो बन्धुर् आत्मैव रिपुरात्मनः। बन्धुरात्मा मनस्तस्य येनात्मैवात्मना जितः। अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत्। जितात्मनः प्रशान्तस्य परमात्मा समाहितः। शीतोष्णसुखदुःखेषु तथा मानापमानयोः। ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः। युक्त इत्युच्यते योगी समालोष्टांशकाञ्चनः। सुहृद्मित्रार्युदासीन मध्यस्तद्वेष्य बन्धुषु। साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते। योगी युञ्जीत सततम् आत्मानं रहसि स्थितः। एकाकी यतचित्तात्मा निराशीरपरिग्रहः। शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः। नात्युच्छ्रितन्नातिनीचं शैलाजिनकुशोत्तरम्। तत्रैकाग्रं मनः कृत्स्न यत जितेन्द्रियक्रियः। उपविश्यासने युञ्ज्यात् योगमात्मा विशुद्धये। समक्कायं शिरोग्रीवन् धारयन्नचलं स्थिरः। सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन्। प्रशान्तात्मा विगतभिर्ब्रह्मचारी व्रते स्थितः। मनः संयम्यमच्चित्तो युक्त आसीत मत्परः। युञ्जन्नेवं सदात्मानै योगी नियतमानसः। शान्तिर्निर्वाणपरमां मत्संस्थामधिगच्छति। नात्यनस्तु योगोऽस्ति न चैकान्तमनश्नतः। न चातिस्वप्नशीलस्य जाग्रतो नैव चार्जुन। युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः। यथा विनियतं चित्तम् आत्मन्येवावतिष्ठते।
तिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त इत्युच्यते तदा यथा दीपो निवातस्थो नेङ्गते सोमपास्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुद्धै योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमत्यन्तिकै यत्तद् बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्रा न चैवायं स्थितश्चलति तत्त्वतः यल्लब्ध्वा चापरल्लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तौ विद्या दुःख संयोग वियोग योग संवितं स निश्चयेन योक्तव्यो योगो निर्विण्ण चेतसा संकल्प प्रभवान् कामांस् त्यक्त्वा सर्वान् शेषतः मनस्वै मनस्वैन्द्रियग्रामं नियम्य समन्ततः शनैरुपरमेत् बुद्ध्या धृतिगृहीतया आत्मसंस्तम्भनं कृत्वा न किञ्चिदपि चिन्तयेत् यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियमैतत् आत्मन्येव वशं नयेत् प्रशान्तमनसं ह्येनै योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषं युञ्जन्नेवं सदात्मानै योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्वमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वै च मयि पश्यति तस्याहं न प्रणश्यामि न च मे न प्रणश्यति सर्वभूतस्थितौ यो मां भजत्येकत्वमाश्रितः सर्वथा वर्तमानोऽपि योगी मयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखौ वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच यो योगस्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वस्थितिं स्थिराम् चञ्चलं हि मनः कृष्ण प्रमादी बलवदृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते असंशयतात्मना योगो दुष्प्राप इति मे मतिः वश्यन्नात्मना तु यतत शक्यो वाप्तुमुपायतः अर्जुन उवाच अयति श्रद्धयोपेतो योगाच्चलितमानसः अप्राप्य योग संसिद्धिं काङ्गतिं कृष्ण गच्छति कच्छिन्नो भयविभ्रष्टश्चिन्ना भ्रमित नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि ये तन्मे संशयं कृष्ण चेतुमर्हस्य शेषतः त्वधन्यः संशयस्यास्य चेता नाह्युपपद्यते श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्याकृतान् लोकान् उषित्वा शाश्वतिः समाः शुचीनां श्रीमतां गेहे योगो भ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशं तत्र तं बुद्धिसंयोगं लभते पौरदेहिनं यतते च ततो भूय संसिद्धौ कुरु नन्दन
पूर्वाभ्यासेन तेनैव ह्रीयते ह्यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नाध्यतमानस्तु योगी संशुद्ध किल्बिषः अनेक जन्म संसिद्धस्ततो याति परां गतिं तपस्विभ्यधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्माभ्यश्चाधिको योगी तस्माद् योगी भव अर्जुन योगीनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः। ओम श्री कृष्णार्पणमस्तु। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण। Chapter 7, Shankar Prabhuji. Unmute Prabhuji, Shankar. Hare Krishna Mataji, Hare Krishna. Hare Krishna. Screen share Mataji, screen share. Not my screen. Hare Krishna Prabhuji, wait a minute. Okay. Wait a minute Prabhuji. Krishna Mataji, Nagaveni by you, adano co-host Madi. I have made Nagaveni Mataji co-host. I think it Screen share. Mataji, shall I continue? Yes, Mataji. Please share the screen, Mataji. 1 minute, Prabhuji. Chitra Mataji will share. Okay. Hare Krishna. Hare Krishna. Thank you, Mataji. Hare Krishna. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Shri Atha Saptamodhyayah Jnana Vijnana Yogaha. Shri Bhagavano Vacha Maya Saktamana Partha Yogam Yunjanmadashrayah Asamshayam Samagram Mam Yatha Jnasyasi Tachruno Jnanam Teham Savijnanam Idam Vakshyamya Sheshatah Yajmatva Neha Bhoyanyat Jnatavyam Avashishyate Manushyanam Sahasreshu Kaschid Yatati Siddhaye Yatataamapi Siddhanam Kaschin Mam Veti Tatvatah भूमिरापो नलो वायुः खम्मनो बुद्धिरेव च अहंकार इति यं मे भिन्ना प्रकृतिरष्टधा अपरेयमितं स्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो ययेतं धार्यते जगत् एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दः के पौरुषं दृशो पुण्यो गन्धः पृथिव्याञ्च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामारागविवर्जितं
धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्त एवेति ताल्विद्धि दत्वहं तेषु ते मयि त्रिभिर्गुणमयैर्भावैरेभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम् दैवी ह्येषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढा प्रपद्यन्ते नराधमाः माययापहृतज्ञान असुरं भावमाश्रितः चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरार्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः उदारा सर्व एवैते ज्ञानी त्वात्मैव वे मतम् आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम् बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा स दुर्लभः कामैस्तैस्तैर्हतज्ञानाः प्रपद्यन्तेऽन्यदेवताः तन्तं नियममास्ताय प्रकृत्या नियथा स्वया यो यो याम्यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विदधाम्यहम् सतया श्रद्धया युक्तः तस्याराधनमीहते लभते च ततः कामान् मय्यैव विहितान् हितान् अन्तवत्तुफलं तेषां तद्भवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः परं भावमजानन्तो ममाव्ययमनुत्तमम् नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजानाति लोको मामजमव्ययं वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमर्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ताः भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः अध्यात्मं कर्म चाखिलं साधिभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्यक्तचेतसः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। हरे कृष्ण हरे हरे कृष्ण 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 हरे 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 राम हरे राम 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 हरे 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 राम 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 हरे हरे कृष्ण राम कृष्ण हरे कृष्ण कृष्ण हरे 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 राम हरे राम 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 हरे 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 राम हरे राम हरे कृष्ण राम हरे राम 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 हरे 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 कृष्ण स्वाति माता जी। हरे कृष्ण माता जी। जी माता जी कंटिन्यू। Chapter 8. Nagaveni, by you, Mataji, co-host make me co-host. जी I made a co-host. Yes, नागवेणी माता जी। हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम श्री परमात्मने नमः।
1 minute. अष्टमोऽध्यायः अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम आदिभूतं च किं प्रोक्तम् आदिदैवं किमुच्यते आदिज्ञकं पुत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमां स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकथा विसर्गकर्मसन्नितः आदिभूतं क्षरो भावः पुरुश्चादिदैवतम् आदियज्ञोऽहमेवात्र देहे देहभृताम्बर अन्तकाले च मामेव स्मन्मुक्त्वा कलेवरं यः प्रयाति समद्भावं याति नास्त्यत्र संशयः यं यं वापि स्मरन् भावं त्यज्यन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् हरे कृष्णा। हरे कृष्णा Mataji. जी। I think Swati Mataji lost connection. यस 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 माता जी। विजय लक्ष्मी माता जी, हरे कृष्णा। प्लीज रेज योर हैंड माता जी। हरे कृष्णा। माता जी हरे कृष्णा। एम के विजय लक्ष्मी माता जी। माता जी रिसाइट योर चैप्टर नंबर 8। हरे कृष्ण माताजी। जी माता जी। तस्मात् सर्वेषु कालेषु मामनुस्मर यद्य च मय्यर्पितमनो बुद्धिर्मावे वैश्यसि संशया अभ्यासयोगेन योगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्या यान्ति पार्थानुचिन्तयन् कविं पुराणमनुशासिताराम् अरुणोनीयां मनुस्मरयेद्यं सर्वस्य दातारमच्चित्य रूपम् आदित्यवर्णं समतं परात्मं प्रयाणकाले मनसाश्चनेन भक्त्या युक्ते योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सततं परं पुरुषमुपैति दिव्यम् यदक्षरं वेदविद्यो वदन्ति विशन्ति यद् यततो वीतरागा यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्परं संग्रहेण प्रवक्ष्ये यतः सर्वाणि संयम्य मनोहृदि निरुद्य च मूर्धायात्मनं प्राणमास्थितो योगधारणम् ओम इत्येताक्षरं ब्रह्म व्याहरन्मनुस्मरन् यः प्रयाति त्यजन् देहं स यान्ति परमां गतिम् अनन्या चेतसा सततं यो मां स्मरति नित्यशः तस्याहं सुलभ पार्थ नित्यायुक्तस्य योगिना मामुपेत्य पुनर्जन्म दुःखालयम् अशाश्वतम् नाप्नुवन्ति महात्मानां तं सिद्धि परमां गति ब्रह्म भुवना लोका पुनरावर्तिनोऽर्जुन मामुपैतेषु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तं न महर्तं ब्रह्मणो विदु रात्रिमिव सहस्रानान्तां ते महारात्रौ विदर्जनः
व्यक्तः सर्वा प्रभवन्तः हरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाक्य सञ्चते सङ्कते भूतग्रामस एवायं भूत्वा प्रलीयते रात्रागमे वशं पार्थ प्रभवत्या हरागमे परस्तस्मातु भावो अन्यो अव्यक्तो व्यक्तस्तास्तनः यं सा सर्वेषु भूतेषु नश्यतु न विनश्यति अव्यक्तोऽक्षर इत्युक्तसमाहु परमां गतिं यं प्राप्य न विवर्तन्ते तद्धाम परमं मम पुरुषं सः परमं पार्थ भक्त्या लभस्त्वनन्यया यस्यान्तःसत्तानि भूतानि येन सर्वमिदं ततं यत्र काले त्वनावृत्ति मावृत्ति चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतऋषभा अग्निज्योतिर्हं शुक्लं षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्मविदो जना धूमो रात्रोस्तथा कृष्णा षण्मासा दक्षिणायनं तत्र चान्द्रमसं योगिर्प्राप्य विवर्तते शुक्लकृष्णागते हेते जगत्शाश्वतमते एकयात्यानावृत्ति मन्य यावर्तते पुनः नैते स्मृति पार्थजानान् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगो युक्ता भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगिं परं स्थानमुपैति चाद्यम् हरे इति श्री भगवद्गीतासु उपनिषत्सु श्रीकृष्णार्जुन संवादे भक्ति वेदांत हरे कृष्ण माता हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण कृष्ण हरे कृष्ण हरे हरे राम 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 हरे हरे कृष्ण कृष्ण हरे हरे राम हरे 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 कृष्णा गणेश प्रभु जी हरे कृष्णा प्लीज raise your hand गणेश प्रभु जी हरे कृष्ण प्रभु जी ओके हरे कृष्ण माता जी जी प्रभु जी हरे कृष्ण हरे कृष्ण हरे राम हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे ओम नमो भगवते वासुदेवाय ओम श्री परमात्मने नमः श्रीमद्भगवद्गीता अथ नवमोऽध्यायः श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रव्यक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे शुभात् राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम् अश्रद्धधाना पुरुषा धर्मस्यास्य परन्तप अप्राप्यमां निवर्तन्ते मृत्यु संसारवर्त्मनि मया ततमिदं सर्वं जगदौ व्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेष्वस्थितः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम् भूतभृन्न च भूतस्थो ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायुः सर्वत्र गो महान् तथा सर्वाणि भूतानि मत्स्यानीत्युपधारय सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् प्रकृतिं स्वामवस्तभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नमवशं प्रकृते वशात्
न च मान्तानि कर्माणि निबध्नन्ति धनञ्जय उदासीन वदासीनमसक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतेः सूयते सचराचरम् हेतुनानेन कौन्तेय जगद्वि परिवर्तते अवजानन्ति मां मूढा मानुषीं तनुमाश्रितम् परं भावमजानन्तो मम भूतमहेश्वरम् मोघाशा मोघकर्माणो मोघाज्ञान विचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्नो मनसो ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्सन्त्यश्च मां भक्त्या नित्या युक्त उपासते ज्ञानयज्ञेन चापन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं क्रतुरहं यज्ञः स्वदाहमहमौषधम् मन्त्रोऽहमेह वाग्मावाच्य महमग्निरहं हुतम् पिताहमस्य जगतो माता धाता पितामहः वेद्यं पवित्रमोङ्कार रुक्सामयजुरेव च गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत् प्रभव प्रलयस्थानं निधानं बीजमव्यवम् तापाम्यहं वर्षन् निगृह्णामृत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुनः त्रैविद्यमांसो मम पातपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोक वश्नन्ति दिव्यान् दिविदोऽव भोगान् ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्मननुप्रपन्ना गतां कामकामा लभन्ते अनन्यया चिन्तयन्तो मां ये जनाः पर्युपासते येषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् येऽप्येन्यदेवता भक्ता यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्य विधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामिभाजानन्ति तत्त्वेनातश्च वन्ति ते यान्ति देवव्रता देवान् पितॄणान्यन्ति पितृव्रताः भूतानि यान्ति भूतेज्य यान्ति मद्याजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्या प्रयुतमश्नामि प्रयतात्मनः यत्करोषि यदश्नासि यज्ञुहोषि ददासि यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेवं मोक्षसे कर्मबन्धनैः संन्यासयोगयुक्तात्मा विमुक्तो मामुपश्यसि सोऽहं सोह सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि तेषु चाप्यहम् अपि चेत् सुदुराचारो भजते मामनन्यभाक् साधुरेव समन्तव्यः सम्यग्स्थितो हि सः क्षिप्रं भवति धर्मात्मा शश्वन् शान्ति निगच्छति कौन्तेय प्रजा जानीह मे भक्त प्रणश्यति माहि पार्थवपाशित्य येऽपि स्योपापयोनयः स्त्रियो वैश्यस्तथा शूद्र स्तेऽपि यान्ति परां गतिम् किं पुनर्ब्राह्मणः पुण्य भक्ता राजर्षयस्तथा अनित्यमसुखं लोकमिमं प्राप्य भजस्व मां मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्तैव ममात्मानं मत्परायणः
ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे राजगुह्ययोगो Hare Krishna, Hare Krishna, Hare Krishna Krishna, Hare Krishna, Hare, Hare Rama Krishna, Hare Krishna Rama, Krishna, Rama Hare Rama, Rama, Hare Hare Hare. Rama, Hare Rama, Hare Rama, Rama Rama, Hare Hare. अथ दशमोऽध्यायः श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रियमाणाय वक्ष्यामि हितकामया न मे विधो सुरगणा प्रभवं न महर्षयः अहम् आदिर्हि देवानां महर्षीणां च सर्वशः यो मामजम् अनादिं च यो च वेत्ति लोकामहेश्वरम् असम्मूढा समर्थ्येषु सर्वपापै प्रमुच्यते बुद्धिर्ज्ञानम् असम्मोहा क्षमा सत्यं धमः समः सुखं दुःखं भवो अभावो भयं चाभयमेव च अहिंसा समता तुष्टिस्तपो दानं यशो यशः भवान्ति भावभूतानां मत्त एव पृथग्विदाः महर्षया सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाता येषां लोका इमा प्रजाः एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सो अवकल्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावा समन्वितः मच्चित्ता मत्गता प्राणा बोधयन्ता परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयन्ति ते तेषाम् एवानुकम्पार्थम् अहम् अज्ञानजं तमः नाशयामि आत्मभावस्तु ज्ञानदीपेन भास्वता अर्जुन उवाच परब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवम् अजं विभुम् आहुस्त्वां ऋषया सर्वे देवार्षिर्नारदस्तथा असितो देवलो व्यासा स्वयं चैवा भविष्यमि सर्वम् एतद्ऋतं मन्ये यन्मां वादसि केशव न हि ते भगवान् व्यक्तिं विदुर्देवान दानवः स्वयम् एवात्मनात्मानं वेत्ता त्वं पुरुषोत्तमा भूतभावन भूतेश देवदेवा जगत्पते वक्तुम् अर्हसि आशेषेण दिव्या हि आत्मविभूतयः याभिर्विभूतिभिर्लोकान् इमांस्त्वं व्याप्य तिष्ठसि कथं विद्यामहं योगिंस् त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया विस्तारेणात्मनो योगं विभूतिं च जनार्दन भूय कथय तृप्तिर्हि शृण्वतो नास्ति मे अमृतम् श्रीभगवानुवाच हन्तते कथयिष्यामि दिव्या हि आत्मविभूतयः प्राधान्यता कुरु श्रेष्ठा नास्ति अन्तो विस्तरस्य मे अहम् आत्मा गुडाकेश सर्वभूताशया अहम् आदिश्च मध्यं च भूतानामन्त एव च आदित्यानां विष्णुर्ज्योतिषं रविरुदंशूनां मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषु यक्षरक्षसां वसूनां पावकश्चास्मि मेरुः शिखरिणामहम् पुरुदशां च मुख्यं मां
विद्धि पार्ता बृहस्पतिं सेनानीनामहं स्कन्धा सरसमस्मि सागरः महर्षीणां भृगुर्महं गिराम् अस्मि एकमाक् अक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्था सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्छैश्रवसम् अश्वानां विद्धि माम् अमृतोद्भवम् ऐरावतं गजेन्द्राणां नरनां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक् प्रज्ञाश्चास्मि कन्दर्पः सर्पानामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यदसमहं पित्राणामार्यमा चास्मि यमः संयामतामहं प्रह्लादाश्चास्मि दैत्यानां कालकालायतामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां पवता अस्मि रामशस्त्राभृतमहं जसानां मकरश्चास्मि श्रोतसामस्मि जानवी सर्गानामादिरन्तश्च मध्यं चैवाहमर्जुन आध्यात्मा विद्यानां वादप्रवदतामहम् अक्षराणामकारोऽस्मि द्वन्द्वा समासक्षय च अहम् एवाक्षयः कालो धाताहं विश्वतोमुखः मृत्युः सर्वाहरश्चाहम् उद्भवश्च भविष्यतं कीर्तिः श्रीर्वाक् च नारीणां स्मृतिर्मेधा धृतक्षमः बृहत्समा तथा साम्नां गायत्री छन्दसामहं मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः द्युतं चलयतामस्मि तेजस्तेजास्मिनमहं जयो अस्मि व्यवसायोऽस्मि सत्त्वतामहं वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामपि अहं व्यासः कवीनाम् उशना कविः दण्डो दमयतामस्मि नीतिरस्मि जिगीषतां मौनं चैवास्मि गुह्यानां ज्ञानावतामहम् यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तद् अस्ति विना यत् स्यान् महाभूतं चराचरम् नान्तो अस्ति ममादिव्यानां विभूतीनां परन्तप एष तुद्देशता प्रोक्तो विभूतेर्विस्तरो मया यद्यद् विभूतिमत्सत्त्वं श्रीमदूर्जितमेव च तत्तद् एवागच्छो त्वां ममो तेजोऽस्मि सम्भवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विस्ताभयम् इदं कृत्स्नम् एकांशेन स्थितो जगत् इति श्रीभगवद्गीतासु उपनिषत्सु ब्रह्मयोगानां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगः। हरे कृष्णा कृष्ण कृष्ण हरे हरे Hare Krishna, Hare Krishna, Krishna Krishna, Hare Rama, Hare Rama, Hare Krishna, Krishna Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. Chapter 11, Lata Shashi Kumar. हरे कृष्णा। ओम नमो हरे भगवते वासुदेवाय। अथ एकदशोऽध्यायः। विश्वरूपदर्शनयोगः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसन्नितं यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम भवाप्यायौ हि भूतानां कृतौ विस्तरशो मया त्वत्तः कमलपत्राक्ष महात्म्यामपि चाव्ययम् एवमेतद्यथा तत्त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम
मन्यसे यदि तच्चक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम् श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोता सहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्याश्चर्याणि भारत इहैकस्तं जगत्कृत्स्नं पश्चाद्या सचराचरं मम देहे गुडाकेश गच्छान्यद्द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम् सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रानयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयम् देवम् अनन्तम् विश्वतोमुखम् दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि बाहा सदृशी सा स्यात् वासस्तस्य महात्मनः तत्रैकस्नं जगत्कृत्स्नं प्रविभक्तामनेकदा अपश्यत् देवदेवस्य शरीरे पाण्डवस्तदा ततः सा विस्मयाविष्टो हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत अर्जुन उवाच पश्यामि देवास्तव देवदेहे सर्वास्तथा भूतविशेषसङ्गान् ब्रह्माण्डमीशं कमलासनस्थं ऋषीश्च सर्वानुरगांश्च दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतो अनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप किरीटिनं गदीनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां निर्निरीक्षं समन्तात् दीप्तानलार्काद्युतिमप्रमेयम् त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानं त्वमव्ययः शाश्वता धर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तं द्याव्या पृथिव्योरिदमं तरं हि व्याप्तं तयेकेन दिशश्च सर्वाः द्रष्टाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मन् अमीहि त्वां सुरसङ्गा विशन्ति केचिद्भीताः प्राञ्जलयो गृह्णन्ति स्वस्ति इत्युक्त्वा महर्षि सिद्धसङ्गाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च साध्याः विश्वेश्विनौ मरुतशोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्गाः वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुबाहुरुपादं बहूदरं बहुद्रष्टाकराळं दृष्ट्वा लोकाः प्रव्यथितास्ततहं नभस्पर्शं दीप्तमनेकवर्णं व्यत्याननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि क्षमं च विष्णु दृष्टा कराळानि चाते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवास अमीत त्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवावनिपालसङ्गैः भीष्मो द्रोणः सूतपुत्रास्तथासौ सहास्मदीयैरपि योधमुखैः वक्त्राणि ते स्वरमाणा विशन्ति दंष्ट्रा कराळानि भयानकानि केचित् विलग्ना दशनान्तरेषु तद्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः यथा नदीनां बहवो वेगाः समुद्रमेवा अभिमुखा द्रवन्ति तथा तवामि नरलोकवीराः विशन्ति वक्त्राण्य अभिविज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गाः विशन्ति नाशाय समृद्धवेगाः तथैव नाशाय विशन्ति लोकाः तवापि वक्त्राणि समृद्धवेगाः विलीह्यसे ग्रसमानः समन्तात् लोकान् समग्रान् वदनेर्जलब्धिः तेजोभिरापूर्य जगत् समग्रं वासस्तवोग्राः प्रतपन्ति विष्णु आख्याहि मे को भवनुग्ररूपो नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं
न हि प्रजानामि तव प्रवृत्तिम्। श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्ताः ऋतेऽपि त्वां न भविष्यन्ति सर्वे एव स्थिताः प्रत्यनीकेषु योधाः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धम् मय्येवेते निहतः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यपि योधवीरान् मया हतास्त्वं जहिमा प्रतिष्ठा युद्धस्वजेतासि रणे सपत्नान्। संजय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानाः किरीटी नमस्कृत्वा भूय एवाह कृष्णं सगद्गदं भीतभीतः प्रणम्य। अर्जुन उवाच स्थाने ऋषिकेश तव प्रकीर्त्या जगत् प्रहस्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गा कस्माच्च तेना नमेरन्महात्मन् गरीयसे ब्रह्मणो अप्यादिकर्ते अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत् त्वमादिदेवाः पुरुषः पुराणः त्वमस्य विश्वस्य परं निदानं वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूप वायुर्यमोऽग्निर्वरुणः शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्ते तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादत्त पृष्ठतस्ते नमोऽस्तु ते सर्वदा एव सर्व अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वाः सखेति मत्वा प्रसवं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि यच्चापहासार्थमसत्क्रतोऽसि विहारशय्यासन भोजनेषु एको तवाप्यच्युत तत्समक्षं तत्क्षामये त्वामहमप्रमेयं पितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीयान् न त्वत्समोऽस्तादभ्यधिकः कुतोऽन्यो लोकत्रये प्रतिमप्रभावा तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीश मीड्यम् पितेव पुत्रस्य सखेव सख्योः प्रियः प्रियायार्हसि देव सोढुम् अदृष्टपूर्वं प्रशितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शया देव रूपं प्रसीद देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते। श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वं न वेदयज्ञा अध्ययनेन दानैः न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपः शक्य अहं नृलोके द्रष्टुं त्वदन्येन कुरु प्रवीरा मा ते द्व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरमीदृग्नमेदं व्यपेतभिः प्रीतमनः पुनस्तं तदेव मे रूपमिदं प्रपश्य। सञ्जय उवाच इत्यार्जुनं वासुदेवास्ततोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास चाभीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा। अर्जुन उवाच स्वस्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्ताः सचेताः प्रकृतिं गतः। श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देव अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदेन तपसा न दानेन न चेज्जया शक्य एवं विदो द्रष्टुं दृष्टवानसि मां यथा भक्त्या त्वनन्यया शक्याः अहमेवं विदोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परं तप मत्कर्मा कृत् मत्परमो मद्भक्ताः संगवर्जितः निर्वैरः सर्वभूतेषु यसा मामेति पाण्डव। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु
ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयोगो नाम एकदशोऽध्यायः। हरे कृष्ण Hare Krishna, राम Hare Krishna, राम Krishna हरे Krishna, हरे Hare Hare, हरे Hare Rama, Hare Hare Ram, Rama, Hare Rama Ram, Rama, Hare Ram Hare. Ram, Hare Hare. Hare Krishna, Hare Rama, Rama Rama, Hare Hare. Rama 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 Hare Hare. Gayatri Devi Mataji, chapter 12. Gayatri Devi Mataji. It's not to be seen. Hare Krishna. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Sri Paramatmane Namaha. Dvadashodhyayah. Arjuna Vacha. भगवानुवाच मया वेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमा मताः ये त्वक्षरम् अनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गम अचिन्त्यं च कूटस्थम् अचलं ध्रुवम् सन्नियामेन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकातरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धरता मृत्युसंसार सागरान् भवामि न चिरात् पार्थ मया वेशितचेतसाम् मयैव मन आधत्स्व मया बुद्धिं निवेशय निवशिष्यसि मय्येव अत ऊर्ध्वं न संशयः अत चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततः माम् इच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थम् अपि कर्माणि कुर्वन् सिद्धिम् अवाप्स्यसि अथैतदपि अप्यसक्तोऽसि कर्तुं मद्योगम् आश्रितः सर्वकर्मफलत्यागं ततः कुरु यत्तात्मवान् श्रेयो हि ज्ञानम् अभ्यासात् ज्ञानात् ध्यानं विशिष्यते ध्यानात् कर्मफलत्यागः त्यागात् शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्र करुण एव च निर्ममो निरहङ्कारः समदुःख सुखक्षमी संतुष्ट सततं योगी यत्तात्मा दृढनिश्चयः मयार्पितमनो बुद्धिर्यो मद्भक्त समे प्रियः यस्मान्नोद्विचते लोको लोकान्नोद्विचते च यः हर्षामर्ष भयोद्वेगैर्मुक्तो यस्मै प्रियः अनपेक्ष सुचिर्दक्ष उदासीनो कर्तव्यतः सर्वारंभा परित्यागी यो मद्भक्त समे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न कांक्षति शुभाशुभ परित्यागी भक्तिमान् यस्मै प्रियः समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्ण सुख दुःखेषु समसंग विवर्जितः तुल्य निन्दास्तुतिर्मौनी संतुष्टो येन केनचित् अनिकेत स्थिरमतिर्भक्तिमान् मे प्रियो नरः ये तु धर्मामृतमिदं यथोक्तं पर्युपासते श्रद्धाना मत्परमा भक्तास्तेतीव मे प्रियः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुन संवादे भक्तियोगो नाम द्वादशोऽध्यायः हरे कृष्णा Hare कृष्णा Krishna. कृष्णा कृष्ण हरे कृष्ण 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 हरे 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 राम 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 हरे हरे Hare Rama, Hare हरे Rama, Hare Hare. महाराज पूजा माताजी चैप्टर 13।
Puja Mataji, chapter 13. Hare Krishna. Hare Krishna. Yes. Hare Mataji, Krishna. Am I start. audible, Mataji? Hare Krishna. Yes, yes. Hare Krishna. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Shri Krishna Chaitanya Prabhu Nityananda Shri Advaita Gadadhara Shivasadi Gaura Bhakta Vrinda. Hare Krishna, Hare Krishna. Krishna Krishna, Hare Hare. Hare Rama, Rama Rama, Hare Hare. Om Shri Paramatmane Namaha. Shrimad Bhagavad Gita. अथ त्रयोदशोऽध्यायः. श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः क्षेत्रज्ञं चापि मां वद्धि सर्वक्षेत्रेषु भारत क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मतं मम तच्क्षेत्रं यच्च याकृच्च यद्विकारी यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचरः इच्छाद्वेषसुखदुःखं सङ्गात् सच्चेन धृतिः एतच्क्षेत्रं समासेन सविकारमुदारतम् अमानित्वमदद्भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःखदोषानुदर्शनम् असक्तिरनभिज्वैन पुत्रदार गृहोद्दिषु नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वम् अरतिर्जन्म संसदि अध्यात्मज्ञान सॉरी माताजी अध्यात्मज्ञान नित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा क्षेत्रं यत्त प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अद्यादिमत्परं ब्रह्म न सत्तनासदुच्यते सर्वत्वपाणिनादं तत् सर्वतोक्षि शिरोमुखं सर्वतश्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वेन्द्रियगुणाभासां सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् तदविज्ञेयं दूरस्थं चान्तिके च तत् अविभक्तं च भूतेषु विभक्तमिव च स्थितं भूतभर्तुर्च तज्ज्ञेयं ग्रसिष्णु प्रभविष्णु च ज्योतिषामपि तज्ज्योतिस्तमः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव विद्यनादि उभावपि विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान् कार्यकारणकर्तृत्वे हेतुप्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदस्योनीनि जन्मसु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्येत्येवमजानन्तः श्रुत्वान्येभ्य उपासते ते अपि तरन्त्येव मृत्युं श्रुतिपरायणः यावत् सञ्जायते किश्चित् सत्त्वं स्थावरजङ्गमम् क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु
तिष्ठन्तं परमेश्वरं विनश्यस्व विनिश्यन्तं यं वः पश्यति स पश्यति समं पश्यन्नि सर्वत्र समवस्थितमीश्वरं न हि नस्यात्मानानं ततो याति परां गतिं प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारं स पश्यति यदा भूततद्भावम् एकस्तमनुपश्यति तत एव स विस्तारः सम्पद्यते तदा अनादित्वा निर्गुणत्वात् परमात्मायमव्ययः शरीरोऽस्त्वपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सूक्ष्मात् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यथा प्रकाशयत्येक कृत्स्नं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्रक्षेत्रज्ञ विभागयोगो नाम त्रयोदशोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे कृष्ण कृष्ण हरे हरे राम Hare Krishna Mataji, I am audible? Hare Krishna. Yes, Mataji. Yes, Mataji. Yes, Mataji. Hare Krishna. Om Shri Paramatmane Namaha. अथ चतुर्दशोऽध्यायः श्री भगवानुवाच परं भूय प्रवक्ष्यामि ज्ञानानां ज्ञानम् उत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिम् इतो गताः इदं ज्ञानम् उपाश्रित्य मम साधर्म्यम् आगताः सर्वेऽपि नोपजायन्ते प्रलयेन व्यथन्ति च मम योनिर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्योनिः अहं बीजप्रदः सत्त्वं रजस्तमः इति गुणा प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिन अव्ययम् तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयं सुखसंगेन बध्नाति ज्ञानसंगेन चानघ रजो रागात्मकं विद्धि तृष्णासंगसमुद्भवं तन्निबध्नाति कौन्तेय कर्मसंगेन देहिनं तस्मात् ज्ञानचं विद्धि मोहनं सर्वदेहिनां प्रमाद आलस्य निद्राभिः तन्निबध्नाति भारत सत्वं सुखे संजयति रजः कर्मणि भारत ज्ञानम् आवृत्य तु तमः प्रमादे संजयत्युत रजस्तमश्चाभिभूय सत्वं भवति भारत रजसत्वं तमश्चैव तमसत्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्या द्विवृद्धं सत्वमित्युत लोभ प्रवृत्तिरारम्भ
कर्मणामशमस्पृहा रजस्य तानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तस्मै तानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृत्ते तु प्रलयं यान्ति देहभृत् तदोत्तमविदान् लोकान् अमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गीषु जायते तथा प्रलीनः तमसि मूढयोनिषु जायते कर्मणा सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम् सत्त्वात् संजायते ज्ञानं रजसो लोभ एव च प्रमादः मोहो तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्थां मध्ये तिष्ठन्ति राजसाः जगन्नः गुणवृत्तिस्था अधो गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति गुणान् एतामतीत्यत्रिन् देहि देह समुद्भवान् जन्म मृत्यु जरा दुःखैः विमुक्तो अमृतमश्नते कैर्लिङ्गैर्त्रीन् गुणान् एतान् अतीतो भवति प्रभो किम् आचार्य कथञ्चेतान् निर्गुणान् अतिवर्तते श्री भगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्ते इत्येवं योऽवतिष्ठति नेङ्गते समदुःखसुखस्वस्थ समलोष्टाश्मकाञ्चनाः तुल्यप्रिया प्रियो धीर तुल्यनिन्दात्मसंस्तुतिः मानपमानयो तुल्यो मित्रारिपक्षयोः सर्वारम्भ परित्यागी गुणातीत स उच्यते माञ्चयो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य Please unmute yourself, Mataji. Hare Krishna. Please unmute yourself. Unmute yourself, Mataji. ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः हरे कृष्णा हरे Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, Rama Rama, Hare Hare. Hare Krishna. Am I audible? Yes, Prabhuji. Yes. Om Shri Paramatmane Namaha. Atha Panchadashodhyayah. Shri Bhagavanu Vacha. Urdhvamulam Adashakam. Ashvattam Prahur Avyayam. Chandamsi Yasya Parnani. Yastam Veda Sa Veda Ved. अधश्चोर्ध्वं प्रसृतास्तस्य शाखाः
गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह ततोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसृता पुराणी निर्मानमोहाजितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञैः गच्छन्त्यमूढा पदम् अव्ययं तत् न तद्भासयते सूर्यः न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यत् अवाप्नोति यच्चात्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धान् इवाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणं येव च अधिष्ठाय मनश्चायं विषयान् उपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढा नानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानः नैनं पश्यन्त्यचेतसः यत् आदित्यगतं तेजः जगद्भासयतेऽखिलम् यच्छन्द्रमसि यच्छाग्नौ तत्तेजो विद्धि मामकम् गामाविश्य च भूतानि धारयाम्यहम् ओजसा उष्णामि चौषधी सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहम् आश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टः मत्तस्मृतिर्ज्ञानम् अपोहनं च वेदैश्च सर्वैरहं येह वेद्यः वेदान्तकृद्वेदवित् एव चाहं द्वामिमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वनन्यः परमात्मेत्युदाहृतः यो लोकत्रयम् आविश्य बिभर्त्यव्यय ईश्वरः यस्माक्षरमतीतोऽहम् अक्षराद् अपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो माम् एवम् असम्मूढः जानाति पुरुषोत्तमम् स सर्वविद् भजति माम् सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदम् उक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे
श्रीकृष्ण अर्जुन संवादे पुरुषोत्तम योगो नाम पंचदशो हरे कृष्ण हरे कृष्ण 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 हरे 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 राम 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 हरे राम हरे राम हरे Hare हरे Rama, Hare Hare, हरे राम Rama हरे Rama, राम हरे राम राम Rama Rama, Hare Hare, राम हरे राम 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 हरे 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 Hare Rama, हरे Hare Rama, राम Rama हरे Rama, राम Hare Hare, हरे राम Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Chapter 16 Dhanya Gayatri Hegde Mataji. Hare Krishna. Hare Krishna. Mataji, please take unmute option. Hare Krishna. Dhanya Gayatri Hegde Mataji. Hare Krishna. Hare Krishna. Mataji. Om Shri Krishna Paramatmane Namaha. Atha Shodashodhyayah Daivasura Sampad Vibhaga Yogaha. Shri Mataji, she has come. Dhanya Mataji is there. Yeah, she's there, but not taking the unmute option, Mataji. There, she's come. Yeah, yes, Hare Krishna. शांति Hare Krishna Mataji. Hare Krishna, your voice is breaking, Mataji. Please see. Mataji, your voice is breaking. Okay, answer. दंभो संपदम जातो प्रवृत्तिं च निवृत्ति च ज्ञानोचम नापि चाचारो न ते अपर पर संभूतम किन्यकायिकां दृष्टिमपलभ्य नष्टात्मानो बुद्धयः कर्माण क्षयाय जगतो हितः मोहगृहीत्वा सदा प्रवर्तन्ते शुचिता चिन्तामपरिमेयां च प्रलयान्तामुपाश्रिता अमुकभोगपरमा एतावदिति निश्चिता आशापाशशतैर्बद्धा कामक्रोधपरायणा ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रु हनिष्ये चापरानपि ईशोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आढ्योऽपि जनवान् अस्मि कोऽन्योऽस्ति सदृशो मया यक्षे दास्यामि मोदिष्ये इत्यज्ञानविमोहिता अनेकचित्तविभ्रान्ता मोहजालसमावृता
प्रसक्ता कामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविता स्तब्धा धनमानमदान्विता यजन्ते नाम यज्ञैस्ते दम्भेन विधिपूर्वकम् अहङ्कारं दर्पं कामं क्रोधं च संस्था परदेशो तद्विषन्मुख्यसूयः तानहं द्विषत क्रूरान् संसारेषु नराधमान् क्षिपाम्यजस्रमशुभान् आसुरीष्वेव योनिषु आसुरीं योनिमापन्ना मूढा जन्मनि जन्मनि माम प्राप्यैव कौन्तेय ततो यान्त्यधमां गतिं त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामक्रोधस्तथा लोभत्रयं त्यजेत् एतैर्विमुक्त कौन्तेय तमोद्वारे स्त्रिभिर्नरः आचरत्यात्मनः श्रेय ततो याति परां गतिम् यशास्त्रविधिमुत्सृज्य यजते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिम् तस्मात् शास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितो ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि इति श्रीभगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः। हरे कृष्ण हरे कृष्ण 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 हरे हरे राम हरे राम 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 हरे राम हरे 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 राम हरे राम हरे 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 राम हरे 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 राम राम हरे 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 कृष्ण चैप्टर 17 सुरेखा माता जी हरे कृष्ण Hare Krishna. I am audible? Yes, Am I Mataji. audible? Yes, Okay. Mataji. अथ सप्तदशोऽध्यायः अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्वितः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषो यो यदृच्छस्त एव सः यजन्ते सात्विका देवान् यक्षरक्षांसि राजसः प्रेतान् भूतगणाश्चान्ये यजन्ते तामसा जनः अशास्त्रविहितं घोरं तप्यन्ते ये तपोजनः दम्भाहंकार संयुक्तः कामरागबलान्वितः कर्षयन्तः शरीरस्थं भूतग्रामम् अचेतसः मां चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदम् इमं शृणु आयुः सत्त्वबलारोग्य सुखप्रीतिविवर्धनः रस्यः स्निग्धः स्थिरा हृद्या आहारः सात्विकप्रियः कट्वम् अमललवणात्यु अत्युष्णतीक्ष्णरुक्षविदाहिनः आहारा राजसस्येष्टा दुःखशोकामयप्रदः यातयामं गतरसं पूतिपर्युषितं च यत् उच्छिष्टमपि चामेध्यं भोजनं तामसप्रियम् अफलाकाङ्क्षिभिर्यज्ञो विधिदृष्टो य इज्जते यष्टव्यमेवेति मनः समाधाय स सात्विकः अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् इज्जते य भरतश्रेष्ठ तं यज्ञं विद्धि राजसं विधिहीनम् असृष्टान्नं मन्त्रहीनम् अदक्षिणम् श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवद्विजगुरुप्राज्ञं पूजनं शौचमार्जनं ब्रह्मचर्यः अहिंसां च शारीरं तप उच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते मनः प्रसादः सौम्यत्वं मौनम् आत्मविनिग्रहः भावसंशुद्धरित्येतत्
तपोमानसमुच्यते श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसं चलमध्रुवं मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसमुदाहृतं दातव्यमिति यद्दानं दीयतेनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतं यत्युप्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसंस्कृतम् अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदाहृतम् ॐ तत्सदिति निर्देशो ब्रह्मणस्त्रिविधः स्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहितः पुरा तस्मादोमित्युदाहृत्य यज्ञदानतपः क्रियः प्रवर्तन्ते विधानोक्तः सततं ब्रह्मवादिनां तदित्यभिसन्धाय फलं यज्ञतपक्रियः दानक्रियाश्च विविधः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतप्रयुज्यते प्रशस्ते कर्मणि तथा सच्छब्दः पार्थयुज्यते यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेत्य नो इह ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रद्धात्रय विभाग योगो नाम सप्तदश हरे कृष्ण कृष्ण हरे कृष्ण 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 हरे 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 राम राम हरे हरे राम राम हरे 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 राम हरे राम राम हरे हरे राम हरे राम Chapter 18, Dr. P. Vasuvadivulkar Rasi Ram. हरे कृष्ण माताजी थैंक यू माताजी हरे कृष्ण ओम श्री कृष्ण परमात्मने नमः अथ अष्टादशोऽध्यायः मोक्ष संन्यास योगः अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वम् इच्छामि वेदितुं त्यागस्य च ऋषिकेश पृथक् केसि निषूदन श्रीभगवानुवाच काम्यानं कर्मणां न्यासं संन्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः त्याज्यं दोषवत् इत्येके कर्म प्राहुर्मनीषिणः यज्ञदानतपः कर्म न त्याज्यम् इति शापरे निश्चयं शृणु मे तत्र त्यागे परदशत्तम त्यागो हि पुरुषव्याघ्र त्रिविध सम्प्रकीर्तित यज्ञदान तपः कर्म न त्याज्यं कार्यम् एव तत् यज्ञोदानं तपश्चैव भावनानि मनीषिणाम् एतान्य अपि दुःकर्माणि सङ्गं त्यक्त्वा बलानि च कर्तव्यानि ते मे पार्थ निश्चितं मदम् उत्तमम् नियतस्य तु संन्यास कर्मणो नोपपद्यते मोहात् तस्य परित्यागस्तामस परिकीर्तितः दुःखम् इत्य एव यत्कर्म कायक्लेशभयात् त्यजेत् स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत् कार्यम् इत्य एव यत्कर्म नियतं क्रियते अर्जुन सङ्गं त्याक्त्वा बलं चैव स त्यागसात्विको मतः न द्वेष्ट्य अकुशलं कर्म कुशलेनानुषज्जते त्यागी सत्त्वसमाविष्टो मोदविचिन्न संशयः
न हि देहप्रदा साख्यं त्यक्तुं कर्माण्य अशेषदः यस्तु कर्म फलत्यागी स त्यागीत्य अभिधीयते अनिष्टम् इष्टं मिश्रं च त्रिविधं कर्मण फलं भवत् अत्यागिनां प्रेत्य न तु सन्न्यासिनां क्वचित् पञ्चैतानि महाबाहो कारणानि निपोतमे सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानां तथा कर्ता कारणं च पृथक्वितं विविधाश्च पृथक् श्रेष्ठा दैवं सैवात्र पञ्चमम् शरीरवाङ्मनोभिर्यत् कर्म प्रारभेदे नर न्यायं वा विपरीतं वा पञ्चैत तस्य हेतवः तत्रैवं सदि कर्तारम् आत्मानं केवलयं दुया पश्यत्य अकृतबुद्धित्वान् न स पश्यति दुर्मतिः यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि स इमाल्लोहान् न हन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविधा कर्म संकरः ज्ञानं कर्म च कर्ता च त्रिदैव गुणभेदतः प्रोच्यते गुणसंख्याने यथा वच्छृणिधान्यभिः सर्वभूतेषु येनैकं भावम् अव्ययम् ईशदे अविभक्तं विभक्तेषु तज्ज्ञानं वित्ति सात्विकं पृथक्त्वेन तु यज्ञानं नानाभावान् पृथक्वितान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं वित्ति राजसं यत् कृत्सनवत्येकस्मिन् कार्ये सक्तम् अहैतुकम् अदत्वात् अल्पं च तत्तामसम् उदाहृतम् नियतं संकरहितम् अरागद्वेदशकृतम् अपलप्रेप्सुन कर्म यत्तत् सात्विकम् उच्यते यत्तु कामेप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासां तत्राजसम् उदाहृतम् अनुपन्दं क्षयं हिंसाम् अनपेक्ष्य च पौरुषं मोहात् आरभ्यते कर्म यत्तत् तामसम् उच्यते मुक्तसङ्को नहंवादी तृतीय उत्साह समन्विताः सत्सिद्ध्यत् असिद्ध्योर्निर्विकार कर्ता सात्विक उच्यते रागी कर्मफल प्रेप्सुर्लुप्तो हिंसात्मको शिशिः हर्षशोकान्विता कर्ता राजस परिकीर्तितः अयुक्त प्राकृत सप्तप्तः षडो नैष्कृतिकोल च विषादी दीर्घसूत्रे च कर्ता तामस उच्यते बुद्धेर्भेदं त्रिदेश्चैव गुणदस्त्रिविधं शृणु प्रोच्यमानम् असेक्षेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्यकार्ये पयाभयः बन्धं मोक्षं सया वेत्ति बुद्धि सा पार्थ सात्विकी यया धर्मम् अधर्मच्च कार्यं साकर्यम् एव च अयदावत् प्रजानाति बुद्धि सा पार्थ राजसी अधर्मं धर्मम् इति या मन्यते तमसावृताः सर्वार्थान् विपरीतां च बुद्धि सा पार्थ धामसि तृतीया यया तारयते मनः प्रोणान्द्रियक्रियाः योगेनाव्यपिशारिण्या तृतीया सा पार्थ सात्विकी यया दुधर्मकामर्तान् तृतीया धारयते अर्जुन प्रसंगेन फलाकाङ्क्षी तृतीया सा पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदम् एव च न विमुञ्चति दुर्मेधा तृतीया सा पार्थ धामसि सुगं त्वयितानि द्रीवितं शृणु मे परदर्शव अभ्यासात् अरबन्धे यत्र दुःखान्तं च निगच्छति यत्तत् अग्रे विषम् इव परिणामे मृदोभमम् तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजम् विषयेन्द्रियसंयोगः यत्तत् अग्रे मृदोभमम् परिणामे विषम् इव तत्सुखं राजसं स्मृतम् यत् अग्रे चानुबन्धे च सुखं मोहनम् आत्मनः निद्रालस्य प्रमोदोत्तम तत्तामसम् उदाहृतम् न तत् अस्ति पृथिव्यां वा दिदि वेदेषु वा पुनः
सत्वं प्रकृतिजैर्मुक्तम् एते यत्येभिशात्रिभिर्गुणैः ब्राह्मणक्षत्रियविषां शूद्राणां स परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः समोदमस्तव शौचं शान्तिरार्जवम् एव च ज्ञानं विज्ञानम् आस्तिक्यं ब्रह्म कर्म स्वभावं च भवाच्यम् शौर्यं तेजोत्रितदाक्ष्यं युक्ते साप्य अपलायनं दानम् ईश्वरभावश्च शास्त्रं कर्म स्वभावजम् कृषिकोरस्य वाणिज्यं वैश्यकर्म स्वभावजं परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजं स्वे स्वे कर्मण्य अभिरतः संसिद्धिं लभते नरः स्वकर्मनिरतचित्तिं यदा विन्दति तच्छृणु यद प्रवृत्तिर्भूतानां येन सर्वम् इदं तदं स्वकर्मणा तम् अभ्यर्च्य सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्व अनुष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्पिषम् सहजं कर्म कौन्तेय सदोषम् अभिनत्यजेत् सर्वारम्भ हि दोषेण धूमो नाग्नेरिवावृतः असक्तबुद्धि सर्वत्र जिदात्म विगतस्पृहः नैष्कर्म्य सिद्धिं परमां संयोसेनाधिगच्छति सिद्धिं प्रोक्तो यदा ब्रह्म तदाप्नोति निपोतमे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परां बुद्ध्या विशुद्धया युक्तो तृतीयात्मानं नियम्य च सप्तादीन् विषयान् त्यक्त्वा रागद्वेषो व्युदश्य च विविक्तसेवी लक्वे आसि यदा वाकायमानश ध्यानयोग परो नित्यं वैराग्यं समुपाश्रितः अहङ्कारं फलं धर्मं कामक्रोधं परिग्रहं विमुच्य निर्मम शान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूत प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते परां भक्त्या माम् अभिजानाति यावान् यस्यामि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशदेतत् अनन्तरं सर्वकार्मण्य अभिषत्सता पूर्वो न मद्व्यपाश्रयः मत्प्रासादात् अवाप्नोति शाश्वतं पदम् अव्ययम् सेदशा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगम् उपाश्रित्य मच्चित्त सततं भव मच्चित्त सर्वदुर्गानि मत्प्रासादत्तरिष्यसि यद् अदसत्सेत्वतम् अहङ्कारान् न श्रेष्यसि विनक्ष्यसि यत् अहङ्कारम् आश्रित्य न योत्स्य इति मन्यते मिथ्यैष व्यवसायते प्रकृतिस्त्वां नियोष्यति स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणः कर्तुं नेच्छसि यन्मोहात् करिष्यस्य अवसोऽभिधत् ईश्वर सर्वभूतानां हृत्ते स अर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि माययः तं येव चरणं गच्छ सर्वभावेन भारत तत्प्रासादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानम् आख्यातं गुह्यात् गुह्यतरं मया विमृश्य यत्तत् अशेक्षेण यदेष्यति तदा कुरु सर्वगुह्यतमं भूय शृणु मे परमं वचः इष्टोऽसि मे दृढम् इति ततो वक्ष्यामि देहितम् मन्मना भव मद्भक्तो मत्याजि मां नमस्कुरु मां ये वैष्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मां येकं शरणं व्रज अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं ते नादपस्काय न भक्ताय कदाचन न साशुषेव वाच्यं न स माप्योऽसूयति य इदं परमं गुह्यं मद्भक्तेष्व अपि तास्यति भक्तिं मयि परां कृत्वा मां ये वैष्यत्य असंशय न स तस्मान् मनुष्येऽसि कश्चिन् मे प्रियकृत्तमः भविता न शमे तस्मात् अन्यप्रियधरो भुवि अत्येष्य यजेस य इमं
धर्म्यं संवादम् आवयोः ज्ञानयज्ञेन देनाहम् इष्टश्यामिति मे मति श्रद्धावान् अनुसूश्यश्च शृणुयात् अभियो नरः सोऽभिमुक्त सुपार्लोगान् प्राणोऽप्यात् पुण्यकर्मणां कच्चित् एतच्छ्रुतं पार्थ त्वयैकाग्रेण चेतसा कच्चित् अज्ञानसम्मोहाय प्रणष्टस्ते धनञ्जय अर्जुन उवाच नष्टो मोहस्मृतिर्लब्धा त्वत्प्रसादान्मयाच्युत स्थितितोऽस्मि कदसन्देह करिष्ये वचनं तव सञ्जय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादम् इमम् अश्रौषम् अद्भुतं रोमहर्षणं व्यासप्रसादात् श्रुतवान् एतत् गुह्यम् अहं वरं योऽहं योगेश्वरात् कृष्णात् साक्षात् कथयत स्वयं राजन् संसृत्य संवादम् इमम् अद्भुतं केशवार्जुनयो पुण्यं पृच्छामि च मुहुर्मुहुः तच्च संसृत्य रूपम् अद्य अद्भुतं हरेः विस्मयो मे महान् राजन् पृच्छामि च पुनः यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धर तत्र श्रीर्विजयो बोधिर्ध्रुवानीतिर्मतिर्ममः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः। हरे कृष्ण हरे कृष्ण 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 हरे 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 राम राम हरे कृष्ण हरे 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 Hare Krishna, everyone. I have put in the chat box regarding the help us in building a beautiful temple of Sri Radha Govinda and Sri Gaur Nitai. So those who are interested, please donate for the construction of a new temple at Kulai, Mangaluru. Also, I thank all the temple seniors for recitation today and blessing us all by their presence. And here we stop the session. Hare Krishna, Hare Krishna. We can chant 3 times Hare Krishna and then we end the session. Hare Krishna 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 Hare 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 కాసేపు చేస్తాను